ओम श्री गुरुभ्यो नमः। हरि ओम। प्राक्कक्षायां प्रथमान्तपदोपस्थाप्य अन्यविशेषणत्वविशेषण दानं दीयते चेदपि तत्र दोषः भाव्यते इत्येवं तावत् तत्र निरूपितमासीत्। चैत्रः एव पचति इत्यस्मिन् स्थले दोषो भवति इत्याद्यपि तत्र निरूपितं। तत्र इदानीं व्याख्यानं। ननु भावनाप्रारकशाब्दबुद्धित्वावच्छिन्नं प्रति आख्यातपदज्ञानत्वेन कारणत्वं स्वीक्रियते। कारणतावच्छेदके भावाख्यातभिन्नत्वं न निवेश्यते। तत्र आख्यातस्य भावे घयः आख्यातस्य भावे घयः इव साधुत्वमात्रार्थत्वात् न दोषः। धात्वर्थमुख्यविशेषकस्य तत्र शाब्दबोधः इत्यतः किञ्चेति किमर्थमारब्धमिति अवतरणिका अत्र उक्ता। भावनाप्रकारकशाब्दबुद्धित्वावच्छिन्नं प्रति आख्यातपदज्ञानत्वेन कारणत्वमित्येव कार्यकारणभावः स्वीक्रियते। तत्र आख्याते कारण कुक्षिप्रविष्ट आख्याते भावाख्यातभेदः न निवेश्यते, अपेक्षा नास्ति। पूर्वं तावत् भावाख्यातभिन्नत्वं निवेश्यते, तथा सति गौरवं भवति इत्येवम् उक्तं, तन्न निवेश्यते। तत्र आख्या किमर्थं तर्हि तत्र गगनेन स्थीयते चैत्रेण सुप्यते इत्यादौ दोषो भवति किल चेत् तत्र आख्यातस्य तत्र नाम भावाख्यातस्थले आख्यातस्य साधुत्वमात्रार्थत्वमेव स्वीक्रियते। तत्र दृष्टान्तः भावे घयः इव पाकः इत्युच्यते। धातुनैव पाकः बुद्धः। तर्हि घञ् इत्यस्य कः अर्थः? तत्र धात्वर्थः एव भावे घञ् नाम तत्र धात्वर्थः एव भावो नाम धात्वर्थः। तर्हि घयः धात्वर्थः एव अर्थः, स च अर्थः धातुनैव बुद्धः पाकः इति क्वचिद्धातुनैव बुद्धः। तर्हि घञ् इत्यस्य का अपेक्षा इति चेत् साधुत्वमात्रार्थत्वमेव तत्र इति यथा तत्र स्वीक्रियते तद्वदत्रापि आख्यातं चैत्रेण सुप्यते इत्यादौ स्थीयते, गगनेन स्थीयते इत्यादौ आख्यातमस्ति चेदपि तस्य कश्चन अर्थः एव नास्ति। अर्थः नास्ति चेत् आख्यातपदज्ञानं कथं कारणं भवति शाब्दबोधं प्रति? स्वार्थोपस्थितिद्वारा। स्वार्थः एव कश्चन नास्ति, अतः स्वार्थोपस्थितिद्वारत्वमेव भज्यते इति कृत्वा तत्र भावनाप्रकारकशाब्दबोध इति कार्यमपि भवता आपादयितुं न शक्यते। येन भावाख्यातस्थलेपि प्रथमान्तमध्याहर्तव्यमिति यद्दूषणमुक्तं तन्न घटते इति जिज्ञासायाम्। तर्हि तत्र कः विशेष्यः इति चेत् धात्वर्थः एव मुख्यविशेष्यो भवतु, धात्वर्थमुख्यविशेषकश्च तत्र शाब्दबोधः भवतु इत्येवं जिज्ञासायाम् उक्तं। किञ्च प्रथमान्तपदोपस्थाप्ये अन्यविशेषणेति विशेषणं चैत्रः इव मैत्रो गच्छति इत्यादौ चैत्रे संख्याभावनयोः अन्वयवारणाय उपात्तम्। तत्र प्रथमान्तपदोपस्थाप्ये अर्थे अन्यविशेषणत्वम् इति विशेषणं दत्तं। तत् किमर्थं दत्तम् इति चेत् चैत्रः इव मैत्रो गच्छति इत्यस्मिन् स्थले चैत्रः अपि प्रथमान्तपदोपस्थाप्यः, मैत्रः अपि प्रथमान्तपदोपस्थाप्यः। अनयोः द्वयोः मध्ये प्रथमान्तपदोपस्थाप्ययोः अर्थयोः द्वयोः मध्ये कस्य मुख्यविशेषत्वं क्व संख्याभावनयोरन्वयः इति निर्णयार्थं तत्र अन्यविशेषणत्वमिति विशेषणं प्रथमान्तपदोपस्थाप्य दत्तं। तत्र चैत्रस्य वारणं भवति तेन। कथं? चैत्रः इव शब्दार्थे सादृश्ये प्रतियोगितासम्बन्धेन प्रकारीभूतः विशेषणीभूतः अस्ति। अतः तत्र चैत्रस्य प्रथमान्तपदोपस्थाप्यत्वम् अस्ति चेदपि अन्यविशेषणत्वमेव अस्ति, अविशेषणत्वं नास्ति इति कृत्वा चैत्रे संख्याभावनयोरन्वयः न भवति, मैत्रे एव भवति इति वक्तुम् अन्य अविशेषणे इति विशेषणं दत्तं। तत्र दोषमुद्घाटयति अन्यविशेषणमित्यस्मिन्। एतादृशदलमाश्रित्य दोषः उच्यते। यद्यन्य अविशेषणीभूते किञ्च यदि अन्य अविशेषणीभूतप्रथमान्ते इत्यादि अयं ग्रन्थः तदर्थमस्ति इत्यभिप्रायः। प्रथमान्ते तदर्थे अन्यविशेषणीभूतप्रथमान्ते इत्यस्ति। प्रथमान्ते नाम प्रथमान्तार्थे इत्यर्थः। प्रथमान्ते अन्वयः न भवति, प्रथमान्तमस्ति प्रातिपदिकं, प्रातिपदिकमिति शब्दः, शब्दे अन्वयो न भवति, अर्थे अन्वयः भवति, अतः तदर्थे इत्येवम्। अन्वयः दुश्शकः इत्याशयेनाः कुत्र संख्याभावनयोः अन्वयः इति। तत्र कुत्र संख्याभावनयोः अन्वयः इति प्रश्नः कृतः, कथं वा शाब्दबोधः इति। अयं प्रश्नः अन्वयः नैव भवति इत्येवं व्यञ्जनया अयं प्रश्नः अस्ति।
पुत्रसङ्ख्याभावनयोरन्वयः इत्यस्य भवताम् अयम् अन्वयः उपपादयितुं न शक्यते भवतां मते इत्येवं। प्रतियोगिताकत्वसंसर्गेण इति तत्र भेदे व्यावृत्त्येकदेशभेदे प्रतियोगिताकत्वसंसर्गेण विशेषणं भवति इत्येवम् एकः पक्षः तत्र निरूपितः। तत्र पक्षः न तत्र दूषणमुक्तं न तावत् चैत्रादौ इत्येवं तत्र दूषणमस्ति प्रायः। एकनिमिषं। न तावत् चैत्र तस्य एवकाराद्भूत अन्ययोगव्यावृत्त्येकदेशभेदे प्रतियोगिताकत्वसंसर्गेण विशेषणत्वादिति अत्र प्रतियोगिताकत्वसंसर्गेण इत्यस्य स्वनिष्ठप्रतियोगिताकत्वसंसर्गेण इत्येवं स्वं तत्र भावना स्वनिष्ठप्रतियोगिताकत्वं तत्र व्यावृत्तौ अस्ति अभावे अस्ति इत्येवं भेदे भेदे अस्ति अभावः नाम भेदः व्यावृत्तिः इति न क्षन्तव्ये भेदः चैत्रः भेदेन्वेति तस्मात् अतः क्षन्तव्यः अत्र स्वपदेन मया भावना इत्युक्तं क्षन्तव्यः स्वपदेन चैत्रः स्वनिष्ठप्रतियोगिताकत्वसंसर्गेण भेदेन्वेति अथवा यद्वा प्रतियोगितानिरूपकतासंसर्गेण चैत्रनिष्ठप्रतियोगितानिरूपकत्वं भेदे अस्ति अनेन संसर्गेण चैत्रः अन्वेति इति वक्तव्ये प्रतियोगिताकत्वसंसर्गः इत्येवम् अंशः उक्तः। भावाख्याते धात्वर्थे अन्वयवारणाय प्रथमान्तपदोपस्थाप्येत्युक्तं तत्र दोषं प्रतिपादयितुमाह नाप्येवकारार्थेति। अत्र प्रथमान्तपदोपस्थाप्य अन्वयः प्रथमान्तपदोपस्थाप्यत्वम् इति विशेषणं किमर्थम् इति चेत् भावाख्यातस्थले धात्वर्थे अन्वयः स्यात् संख्यायाः यतोहि अन्य अविशेषणीभूतः अर्थः भावाख्यातस्थले धात्वर्थमुख्यविशेषकः बोधः स्वीक्रियते तैः तत्र किं स्यात् संख्यायाः अन्वयः स्यात् अतस्तद्वारणार्थं प्रथमान्तपदोपस्थाप्यमिति उक्तमस्ति तमंशमादाय इदानीं दूषणमुच्यते नाप्येवकारार्थमित्येव नापि एवकारार्थभूतायां व्यावृत्तौ इति तद् प्रथमान्तपदोपस्थाप्यत्वमिति मनसि निधाय इदं दूषणमस्ति। संख्यायाः अन्वयः इति तथा च एकत्वविशिष्टचैत्रान्यवृत्तिः पाकभावना भावः इति शाब्दबोधः इति भावः अस्मिन् पक्षे एवकारार्थभूतायां व्यावृत्तौ भावनायाः अन्वयः चैत्रभिन्ने संख्यायाः अन्वयः तत्र कथं शाब्दबोधः भवति एकत्वविशिष्टचैत्रान्यवृत्तिः एकत्वविशिष्टः यः चैत्रान्यः इत्येवम् अन्यस्मिन् संख्यायाः अन्वयः अतः एकत्वविशिष्टः यः चैत्रान्यः तद्वृत्तिः पाकभावना भावः अयम् अभावः अत्र मुख्यविशेषत्वेन इति स्वीकृतः चैत्रान्यवृत्तिः पाकभावनायाः अभावः इत्येवम् इति शाब्दबोधः भवतु अत्र मया प्राक् उक्तम् अभावः चैत्रान्यस्मिन् अन्वेति एकत्वविशिष्टः यः चैत्रान्यः सः पाकभावना भाववान् इति मया उक्तं तस्मिन् पक्षे अभावः अन्यविशेषणीभूतः एव अस्ति इति कृत्वा तत्र भावनायाः अन्वयः उपपादयितुं न शक्यते इत्यपि दूषणं वक्तुं शक्यते इति मया उक्तं परन्तु इदानीम् अभावः एव मुख्यविशेष्यः इति स्वीक्रियते सः दोषो नास्ति परन्तु एकत्वस्थले सः दोषो भवति एकत्वं को अन्वयति चैत्रान्यस्मिन् अन्वयति चैत्रान्यः यः पदार्थः अस्ति सः अभावे विशेषणीभूतः अस्ति वृत्तित्वसम्बन्धेन इत्येवम् अतः एकत्वस्थले अयं दोषः वक्तुं शक्यते अस्तु एतादृशशाब्दबोधो भवति तत्र समाधानम् इति तत्र नैयायिकेन तत्र यदुक्तं तत्र समाधानमुच्यते तयोः नाम अत्र अभावः एवञ्च भेदवान् उनयोः तदेव अत्र उच्यते व्यावृत्ति अन्य एतयोः इत्येवं व्यावृत्तिः अन्यः इत्यनयोः एवकारार्थयोः इत्यर्थः तयोर्नाम व्यावृत्ति अन्य इत्यनयोः प्रथमान्तपदोपस्थाप्यत्व भावादिति अनयोः प्रथमान्तपदोपस्थाप्यत्वं न चैत्रः घटः इत्यादीनामेव प्रथमान्तत्वं निपातानां तत्त्वाभावः इत्यभिमानः निपातानां प्रथमान्तत्वं नास्ति इत्यभिमानेन एवं तावत् निरूपणं कृतमस्ति तमेव विशदयति कथं निपातानाम् इदं नास्ति न अत्र पूर्वपक्षी न च अव्ययोपरि सुपोलोपेन अभिमानः इत्युक्तं वस्तुतः तथा नास्ति निपातानामपि प्रथमान्तत्वं वक्तुं शक्यते इत्यभिप्रायेण न च सुपोलोपेन इति तत्र विवरणं क्रियते न एव इव इत्यादीनामपि इत्यादीनि यानि अव्ययानि वर्तन्ते
तेषाम् अर्थवदधातुरप्रत्ययः प्रातिपदिकमित्यनेन प्रातिपदिकत्वात् तेभ्यः सप्तानामपि विभक्तीनाम् एकवचनानि उत्पद्यन्ते। न एव इव इति ये शब्दाः वर्तन्ते तेषां शब्दानाम् अर्थवत्वमस्ति। नै इत्यस्य कश्चन अभावः इत्याद्यर्थः, एवकारस्य अन्ययोगव्यावृत्तिः, इव इत्यस्य सादृश्यमित्येवम् अर्थवत्वमस्ति। धातुभिन्नाः इमे शब्दाः प्रत्ययभिन्नाः प्रत्ययान्तभिन्नाः वर्तन्ते। अतः अर्थवदधातुरप्रत्ययः प्रातिपदिकमित्यनेन एतेषाम् अव्ययानां प्रातिपदिकसंज्ञा अबाधिता। प्रातिपदिकसंज्ञायां सत्यां सौजसमोडित्यादिना तत्र सप्त अपि विभक्तयः, विभक्तीनां यानि एकवचनानि सु अं ता ञे ङस् इत्येवं रूपेण यानि एकवचनानि वर्तन्ते, एकवचनस्थले सप्त विभक्तयः याः वर्तन्ते ताः सर्वाः अपि विभक्तयः अत्र उत्पद्यन्ते भवितुमर्हन्ति। अव्ययानात् अनन्तरम् अव्ययानां प्रातिपदिकत्वात्, प्रातिपदिकादनन्तरं सुबुत्पत्तिः इष्यते। परन्तु अव्ययादाप्सुपः इत्यनेन लुक् संज्ञकेन लोपेन अपहारः। अत्र अव्ययादाप्सुपः इत्यनेन सूत्रेण तेषां सुपाम् अथवा तासां सुविभक्तीनाम् अत्र लुक् संज्ञकेन लोपो भवति। एवम् अतः अपहारः कृतः। प्रत्ययलोपे प्रत्ययलक्षणमिति प्रत्ययलक्षणेन प्रथमाद्यन्तत्वमिति भावः। प्रत्ययलोपेपि प्रत्ययस्य कार्यं तत्र नाम प्रत्ययान्तत्वं प्रथमान्तत्वमिति अत्र उपपादनं कर्तुं शक्यते। अतः प्रत्ययलक्षणेन प्रथमाद्यन्तत्वम् इति अत्र उपपादनं कर्तुं शक्यते। प्रथमान्तत्वमिति अंशः अव्ययस्यापि सम्भाव्यते इत्येवं। तदर्थः प्रथमान्तपदोपस्थाप्यः इत्यपि उपपादनं कर्तुं शक्यते इत्यभिप्रायः। तत्र सम्प्रतिपन्नं दृष्टान्तमाह दधीतिवत्, दधि तिष्ठति इतिवत्। सम्प्रतिपन्नम् इदं सर्वैः स्वीक्रियते। तत्र दधि वारि इत्यादीनामपि सुपः लुकालुप्तत्वेन प्रत्ययलक्षणेन प्रथमान्तत्वं यथा स्वीक्रियते तद्वदत्रापि एवकारस्थलेपि दधिवारि इत्यादि नपुंसकलिङ्गे तत्र सुपः लोपः अस्ति इति कृत्वा लुकालुप्तमस्ति इति कृत्वा पुनः प्रत्ययलोपे प्रत्ययलक्षणमित्यनेन प्रथमान्तत्वं तत्र उपपाद्यते। तेन दधि इति प्रथमान्तपदेन उपस्थाप्यमानः अर्थः इति वक्तुं शक्यते। स्वीक्रियते च तथा सर्वैः, तद्वदत्रापि स्वीक्रियताम् इत्येवम्। अतः प्रथमान्तत्व अविरोधः इति एव शब्दस्य तत्त्व अविरोधे एव शब्दस्य प्रथमान्तत्वम् इदानीं व्यवस्थापितं। तथा सति तदर्थस्य प्रथमान्तपदोपस्थाप्यत्वात् न दोषः इति भावः। अतः पूर्वं यद् अत्र निरूपितं व्यावृत्तिः अन्यः इत्यनयोः प्रथमान्तपदोपस्थाप्यत्वात् भावः इति यदुक्तं तत्र प्रथमान्तपदोपस्थाप्यत्वमेव अस्ति इति अत्र उपपादनं कर्तुं शक्यते इति नैयायिकानां शङ्का। तत्र समाधानमुच्यते, समाधत्ते। तथा त्वेपि प्रथमान्तत्वम् अव्ययस्य प्रथमान्तत्वम् अङ्गीकृतं भवतु, तथापि अन्यः दोषः अस्ति। एवकारार्थयोः व्यावृत्त्यन्ययोः प्रथमान्तपदोपस्थाप्यत्वे अपि इत्यर्थः। तथा त्वेपि नाम प्रथमान्तपदोपस्थाप्यत्वं भवता तत्र एतादृशी व्याकरणप्रक्रियानुरोधेन स्वीक्रियते चेदपि इति। अनुभव अनापत्तेः इत्येवं तत्र संख्यायाः भावनायाः चैत्रे अन्वयः प्रतीयते अनुभूयते सः न स्यात् इति। त्वया भावनायाः एवकारार्थव्यावृत्तो अन्वयस्वीकारेण एतदनुभवः नोपपद्येत इति भावः। एतदनुभवो नाम चैत्रे भावनाद्यन्वयः तदनुभवः सः नोपपद्यते। किमर्थं? भवता भावनायाः एवकारार्थव्यावृत्तो अन्वयस्वीकृतः। पाकानुकूलकृत्यभावः इत्येवम् अंशः भवता उच्यते। चैत्रे भावनायाः अन्वयः न स्यात् इत्येवं। दोषान्तरमप्याह चैत्रान्येष्विति अन्वयद्वयमस्ति इति कृत्वा दोषद्वयम्। संख्यायाः अन्यस्मिन् अन्वयः भावनायाः अव्यावृत्तोऽन्वयः इति अंशद्वयमस्ति इति कृत्वा द्वितीयं दूषणं चैत्रान्येषु। आख्यातार्थसंख्यायाः एवकारार्थे अन्यस्मिन् अन्वयात्, आख्यातार्थसंख्यायाः एवकारार्थः यः अन्यः तस्मिन् अन्वयः स्वीकृतः अन्वयात् तत्र बहुत्व सत्वेपि चैत्रः एव पचति एकवचनान्तः एव प्रयुज्यते। यद्यपि चैत्रान्ये अनेके जनाः वर्तन्ते चेदपि तत्र
एकवचनान्ततये एव प्रयोगः भवति। चैत्रः एव पचति एकवचनान्तत्वेन एव प्रयुज्यते, सः नोपपद्येत भवन्मते। पचन्ति इति बहुवचनान्तस्य न्यायत्वादिति भावः। यदि संख्या अन्यस्मिन् अन्वेति, अन्यपदार्थः यदि अनेके वर्तन्ते तथा सति बहुवचनमेव तत्र स्यात्, परन्तु चैत्रः एव पचति इत्येव प्रयोगः साधुः। अत एव एकवचनान्त प्रयोगादेव, यस्मात् चैत्रान्ये पदार्थाः बहवः वर्तन्ते चेदपि संख्या एकवचनान्त प्रयोगः एव साधुः। अत एव अयमपि पक्षः निरस्तो भवति व्युत्पत्तिवैचित्र्येण कार्यकारणभावान्तरस्वीकारेण। एवकारार्थस्थले कार्यकारणभावान्तरं स्वीकृत्य तादृश एवकारार्थ अन्ययोगव्यावृत्त्यर्थक एवकार समभिव्याहृत आख्यातस्थले संख्याभावनयोः एवकारार्थेऽप्यन्वयः चैत्रादिष्वप्यन्वयः इत्येवं कार्यकारणभावद्वयं स्वीकृत्य यदि निरूपणं क्रियते चेत् चैत्रे पाकभावनान्वय अनुभव अनापत्तिरपि न अस्मन्मतेत्याह पाकानुकूलकृतिमच्चैत्रे। यत् प्रथमं दूषणमुक्तं तदत्र नास्ति, यतोहि पाकानुकूलकृतिः चैत्रे अन्वेति, वारद्वयम् अन्वयः अस्ति किल। चैत्रेऽप्यन्वेति कृतिः अभावेऽप्यन्वेति इत्येवं तत्र दोषः उच्यते तद्बहुत्वेन। चैत्रान्यगतबहुत्वेन पूर्वं यः दोषः सः अत्राप्यस्ति। चैत्रान्यगतबहुत्वमस्ति इति कृत्वा अत्रापि इदानीं श्रमः अस्त्येव। बहुत्वेन एकवचनस्य तदुपात्त एकत्वस्य एकवचनस्य तत्र अन्वय अनुपपत्तेः इत्यस्ति। एकवचनस्य पदस्य अन्वयः न भवति इति कृत्वा तदर्थस्य। अन्यविशेषणीभूतेति विशेषणादाः चैत्रस्य अन्यविशेषणत इत्येवं। किञ्चित् चैत्र अन्यविशेषणीभूतः एव अस्ति इति, अतः अपि तत्र अन्वयः न भवति इत्यभिप्रायः। इति अत्र अंशः अस्माभिर्दृष्टः। तदुत्तरकाले अन्यविशेषणत्वस्य परिष्कारान्तरेण समर्थनस्य खण्डनमित्येवमस्ति। अन्य अविशेषणत्वस्य परिष्कारान्तरेण समर्थनस्य खण्डनं। परिष्कारान्तरेण यत् समर्थनं तस्य खण्डनम् इत्येवम्। न च चैत्रपदस्य विशेष्यतया विशेषणतया च वारद्वयम् अर्थबोधकत्वम्। ततश्च पाकानुकूलकृतिमान् चैत्रः पाकानुकूलकृत्यभाववान् चैत्रान्यः इति शाब्दबोधः। इतर अविशेषणत्वं च मुख्यविशेष्यत्वाभावविशिष्टं यद्विशेषणत्वं तदभावः इति वाच्यम्। इतर अविशेषणत्वं नाम अन्य अविशेषणत्वम् एवं रूपेण परिष्कुर्मः। तथा सति चैत्रस्य अत्र मुख्यविशेष्यत्वं प्रथमान्तपदोपस्थाप्य अन्यविशेषणत्वे सति प्रथमान्तपदोपस्थाप्यत्वं चैत्रस्य वक्तुं शक्यते। संख्याभावनयोः अपि तत्र चैत्रेऽप्यन्वयः अन्यत्र अन्वयः भवति चेदपि भवतु, चैत्रे अन्वयः समर्थितः भवति इत्येवम् अभिप्रायः अस्ति। चैत्रपदस्य विशेष्यतया विशेषणतया च वारद्वयम् अर्थबोधकत्वम् व्युत्पत्तिवैचित्र्यम् अङ्गीकृत्य एवकारार्थस्य सद्भावात् पचति इत्यर्थस्य यथा वारद्वय वारद्वयमन्वयः अथवा पचति इति पदस्य वारद्वयमर्थबोधकत्वं यथा तद्वत् चैत्रपदस्यापि वारद्वयमर्थबोधकत्वं भवतु। इतोपि नाम पूर्वम् एवकारस्य सद्भावात् पचति पदस्य वारद्वयमर्थबोधकत्वं स्वीकृतम्, इदानीं चैत्रपदस्यापि भवतु इत्येवम्। ततश्च तत्र बोधः कथं भवति इति चेत् पाकानुकूलकृतिमान् चैत्रः आख्यातार्थः कृतिः संख्या इत्येतद्द्वयमपि चैत्रेव अन्वेति।
तादृशसङ्ख्याभावनयोः प्रथमान्तार्थे अन्वयः अस्ति एव। चैत्रः प्रथमान्तार्थः अस्ति। अनन्तरम् अन्य अविशेषणत्वम् अग्रे व्यवस्थाप्यते। पाकानुकूलकृत्यभाववान् चैत्रान्यः। पुनः चैत्रः वारद्वयमन्वयः इत्येवमुक्तम्। तर्हि तत्र भेदेपि एवकारार्थभूतभेदेपि चैत्रः अन्वयति। चैत्रप्रतियोगिकभेदवान् इत्येवम्। तत्र पुनः पचति इत्यस्य द्विवारमन्वयः उक्तः। अतः पाकानुकूलकृतिरपि प्रतियोगितासम्बन्धेन अभावे अन्वयति। तस्मात् पाकानुकूलकृत्यभाववान् चैत्रान्यः। चैत्रः पचति, चैत्रान्यः न पचति इत्येवम् अभिप्रायेण चैत्रः एव पचति इत्यत्र एवं रीत्या शाब्दबोधः भवति इति शाब्दबोधः। तावतापि इतर अविशेषणत्वम् अत्र कथम् उपपादनीयम् इत्येवं श्रमः स्यात्। तदर्थमुच्यते इतर अविशेषणत्वञ्च मुख्यविशेष्यत्वाभावविशिष्टं यद्विशेषणत्वं तदभावः इति भवतु। अत्र मुख्यविशेष्यत्वाभावविशिष्टं यद्विशेषणत्वं सामान्यतः सिषाधीशा विरहविशिष्ट इत्यादि यथा उच्यते तद्वत् विशेषणत्वं नापेक्षते। इतर अविशेषणत्वं नाम विशेषणत्वं नापेक्षते। यदि विशेषणत्वस्य उपरि मुख्यविशेष्यत्वमस्ति चेत् सह्यते। विशेषणत्वस्य उपरि नाम विशेषणत्वस्य उपरि विशेष्यत्वमिति न तद् तथा अस्माभिः तत्र दलं दत्तं चेत् सिद्धिः नापेक्षते। सिद्धिसमकाले सिषाधीशा अस्ति चेत् चलति इति यथा तद्वत् विशेषणत्वं नापेक्षते। यदि विशेषणत्वमस्ति मुख्यविशेष्यत्वमप्यस्ति तर्हि चलति। अतः मुख्यविशेष्यत्वम् उत्तेजकम्। इतर अविशेषणत्वस्थले विशेषणत्वं प्रतिबन्धकवत् स्वीक्रियताम्, मुख्यविशेष्यत्वम् उत्तेजकम्। अतः मुख्यविशेषत्व अभावविशिष्टं यद्विशेषणत्वम् उत्तेजकाभावविशिष्टं यत् प्रतिबन्धकमित्युच्यते तद्वत् मुख्यविशेष्यत्वाभावविशिष्टं यद्विशेषणत्वं तदभावः। नाम विशेषणत्वं नापेक्षते वस्तुतः, परन्तु मुख्यविशेष्यत्व सहितं विशेषणत्वमस्ति तर्हि श्रमः नास्ति। तत्र इतर अविशेषणत्वमिति वक्तुं शक्यते इत्येवं। प्रकृते च अयमभावः त्रेधा लभ्यते। कथम् इति चेत् तत्र मुख्यविशेष्यत्वं नास्ति, विशेषणत्वमपि नास्ति। मुख्यविशेष्यत्वमपि नास्ति, विशेषणत्वमपि नास्ति, तर्हि तत्र इतर अविशेषणत्वमिति वक्तुं शक्यते। मुख्यविशेष्यत्वमपि नास्ति, विशेषणत्वमपि नास्ति, नाम कश्चित् पदार्थे एव शाब्दबोधे न भासते, तत्र इतर अविशेषणत्वमिति वक्तुं शक्यते। यथा तत्र भूतले घटः अस्ति इत्यत्र आकाशः, आकाशे विशेषणत्वमपि नास्ति, मुख्यविशेष्यत्वमपि नास्ति। एवं तत्र विशेष्याभावप्रयुक्तविशिष्टाभावः लभ्यते। अस्तु, इदानीं मुख्यविशेष्यत्वम् अस्ति, अनन्तरं विशेषणत्वम् अस्ति। मुख्यविशेष्यत्वम् अस्ति, विशेषणत्वमप्यस्ति। यथा प्रकृतस्थले चैत्रे मुख्यविशेष्यत्वमप्यस्ति, विशेषणत्वमप्यस्ति। अस्मिन्नपि स्थले इतराविशेषणत्वम् उपपादयितुं शक्यते। तत्र विशेषणाभावप्रयुक्तविशिष्टाभावः उपपादयितुं शक्यते। इदानीं नाम मुख्यविशेष्यत्वमप्यस्ति, विशेषणत्वमप्यस्ति चेत् विशेषणाभावप्रयुक्तविशिष्ट। मुख्यविशेष्यत्वाभावः विशेषणं, तदभावप्रयुक्त विशिष्टाभावः इत्येवं वक्तुं शक्यते। अनन्तरं मुख्यविशेष्यत्वमस्ति, विशेषणत्वं नास्ति। रामः ग्रामं गच्छति इत्यस्मिन् स्थले रामस्य मुख्यविशेष्यत्वम् अस्ति, विशेषणत्वं नास्ति। अन्यतराभावप्रयुक्त उभयाभावः तस्मिन् इत्येवं रीति इतराविशेषणत्वम् उभयाभावप्रयुक्त इतराविशेषणत्वं रामः ग्रामं गच्छति इत्यत्र रामे अस्ति। अतः त्रेधा अयमभावः लब्धुं शक्यते। प्रकृतस्थले चैत्रः एव पचति इत्यस्मिन् स्थले तु विशेषणाभावप्रयुक्तविशिष्टाभावः अत्र वक्तुं शक्यते। मुख्यविशेष्यत्वाभावः विशेषणं तन्नास्ति इति कृत्वा विशेषणाभावप्रयुक्तविशिष्टाभावः अत्र लभ्यते। तेन इतराविशेषणत्वमिति अत्र उपपादनं कर्तुं शक्यते। इतराविशेषणत्वे सति प्रथमान्तपदोपस्थाप्यत्वं चैत्रस्य अस्ति,
इति कृत्वा संख्याभावनयोः तत्र अन्वयः उपपादनं कर्तुं शक्यते इत्येवं यदि निरूपणं क्रियते तथा न वाच्यं। किमर्थं तथात्वेपि चैत्रः मैत्रश्च गच्छतः चैत्रः मैत्रादयश्च गच्छन्ति इतिवत् द्विवचनबहुवचनयोरप्यापत्तेः। यदि भवता तथा अन्वयः स्वीक्रियते तर्हि चैत्रो मैत्रश्च गच्छतः इदानीं चैत्रस्य गमनं मैत्रस्यापि गमनमस्ति चैत्रः मैत्रश्च गच्छतः इति प्रयोगः साधुः अस्ति तद्वत् अत्र इदानीं द्विवचनं बहुवचनमपि तत्र स्यात् इत्येवम् आपत्तिः। कथम् इति चेत् तत्र उच्यते अग्रे व्याख्याने एवम् उक्तमस्ति चैत्रः एकः तत्र अस्मिन् स्थले एकः कर्ता चैत्रः अपरः कर्ता मैत्रः तयोः द्वित्वमस्ति इति कृत्वा आख्याते द्विवचनं भवति इत्येवं चैत्रः एकः कर्ता मैत्रः अपरः कर्ता तयोः द्वित्वमस्ति इति कृत्वा आख्यातेपि द्वित्वमायाति आख्याते द्वित्वं नाम आख्याते द्विवचनं भवति आख्यातस्थले तद्वत् अत्र चैत्रः अपि कर्ता चैत्रान्योऽपि कर्ता तस्मात् चैत्रान्यः यद्येकः तर्हि अत्र पचतः इति द्विवचनं स्यात् यदि चैत्रान्ये बहवः तर्हि बहुवचनं स्यात् पचन्ति इति तत्र अत्र उक्तं चैत्रमैत्रादयश्च गच्छन्ति चैत्रे एकत्वं मैत्रादयः इत्यत्र बहुत्वं मिलित्वा आख्याते बहुत्वमायाति चैत्रः मैत्रादयश्च गच्छन्ति इत्यत्र आख्यात यथा बहुवचनं भवति तद्वदत्र चैत्रान्ये बहवः वर्तन्ते चेत् बहुत्वमपि तत्र पचन्ति इति बहुवचनप्रयोगः स्यात् इति द्विवचनबहुवचनयोः अप्यापत्तिः। न च चैत्रो गच्छति न मैत्रः इतिवद् एकवचनोपपत्तिः। एवं यद्यपि भवता चैत्रो मैत्रश्च गच्छतः चैत्रः मैत्रादयश्च गच्छन्ति इति दृष्टान्तमादाय द्विवचनं बहुवचनं च स्यात् चैत्रान्यः एकश्चेत् तत्र द्विवचनं चैत्रान्यः अन्यौ चैत्रान्ये यदि अनेके वर्तन्ते तर्हि तत्र बहुवचनमपि स्यात् इत्यादि यद्दूषणमुक्तं सामान्यतः एवं तत्र यद्दूषणमुक्तं तदिदानीं तत्र विरुद्धः दृष्टान्तः तादृशदृष्टान्तेन अत्र द्विवचनं वा बहुवचनं वा भवेदित्युक्तं परन्तु तत्र अन्यः अपि दृष्टान्तः मया दर्शयितुं शक्यते चैत्रः गच्छति न मैत्रः इत्यस्ति तर्हि अस्मिन् स्थले एकवचनमेव दृश्यते चैत्रोऽपि कर्ता मैत्रोऽपि कर्ता परन्तु तत्र एकवचनमेव श्रूयते चैत्रः गच्छति न मैत्रः तेन किं ज्ञायते यत्र कृतिरन्वेति तत्रैव संख्या सामान्यतः संख्या एव तत्र बुध्यते इदानीं कृतिः गमनानुकूलकृतिः कस्य अस्ति चैत्रस्य अस्ति अतः संख्या अपि तदीया एव बुध्यते मैत्रे गमनानुकूलकृतिर्नास्ति न मैत्रः इत्युच्यते गमनानुकूलकृतिर्नास्ति इति कृत्वा तत्र संख्या तदीयसंख्या अपि अत्र न बुध्यते पूर्वं तावत् सर्वेषां गमनकृतिः आसीदिति कृत्वा तत्र संख्यायाः परिवर्तनं जातं चैत्रोऽपि गच्छति मैत्रोऽपि गच्छति अतः द्विवचनं चैत्रोऽपि गच्छति मैत्रादयश्चापि गच्छन्ति अतः बहुवचनं तद्वदत्र नास्ति संख्या कृतिः चैत्रस्यैव मैत्रस्य नास्ति अतः यस्य कृतिः तदीया संख्या एव तत्र बुध्यते इत्येवं वदामः प्रकृते कृतिः कस्य अस्ति चैत्रस्य अस्ति चैत्रभिन्नस्य कृतिर्नास्ति कृत्यभावः इत्येव उच्यते अतः चैत्रसङ्ख्यानुरोधेनैव तत्र संख्या भवति चैत्रः एकः इति कृत्वा चैत्रः एव पचति इति एकवचनान्ततया प्रयोगः वक्तुं शक्यते अतः चैत्रो गच्छति न मैत्रः इतिवद् एकवचनोपपत्तिः अत्र यथा एकवचनमस्ति कृत्याश्रये एकवचनम् एकत्वं यथा दृश्यते तदनुरोधेन कृत्याश्रयस्य या संख्या सैव संख्या तत्र आख्यातेन बुध्यते इति यथा नियमः तद्वदत्रापि उपपादनं कर्तुं शक्यते किल इति चेत् तथात्वे तत्र गच्छति पद अनुषङ्गेण भिन्नवाक्यत्ववत् इहापि मुख्यविशेष्यभेदेन भिन्नवाक्यत्वापत्तेः चैत्रः गच्छति न मैत्रः इति वाक्यद्वयमस्ति
चैत्रः गच्छति, न मैत्रः न गच्छति इत्येवम्। अत्र गच्छति पदस्य अनुषङ्गम् अङ्गीकृत्य अस्माभिः किं स्वीक्रियते? अन्वयः स्वीक्रियते। तत्र न मैत्रः इति नामसमभिव्याहृतः निपातो वा अथवा क्रियासमभिव्याहृतः निपातो वा? नामसमभिव्याहृतः निपातश्चेत् मैत्रान्यः इत्येवं भवति। मैत्रान्यः यः चैत्रः सः गच्छति, मैत्रापेक्षया भिन्नः चैत्रः सः गच्छति। इदानीं मैत्रे गमनं न निषिध्यते, मैत्रः गच्छति वा न वा तदन्यदेतते। तस्य गमनमस्ति चेदपि मैत्रभिन्नश्चैत्रः गच्छति। यथा रामोऽपि वनं प्रति गच्छति, सीतापि गच्छति। सीता भिन्नः रामः, सीतापेक्षया भिन्नः रामः वनं गच्छति इति वक्तुं शक्यते। सीतापि गच्छति, सीता भिन्नः रामोऽपि गच्छति। तद्वत् मैत्रोऽपि गच्छति, मैत्रभिन्नः चैत्रोऽपि गच्छति इत्येवम् अभिप्रायः स्यात्। अतः तत्र अयं नामसमभिव्याहृतः नै न, अपि तु क्रियासमभिव्याहृतः नै अस्ति। तर्हि क्रियापदमेव नास्ति अत्र। मैत्रः गच्छति, क्षन्तव्य, चैत्रः गच्छति, न मैत्रः, क्रिया एव नास्ति अत्र इति इत्येतदर्थं किं स्यात्? तत्र गच्छति इत्यस्य वारद्वयम् अर्थबोधकत्वम् इत्येवं स्वीकार्यं स्यात्। तदर्थमिति तदपेक्षया गच्छति इत्यस्य अनुषङ्गः भवतु, तदत्र उच्यते। तथात्वे तत्र क्रियासमभिव्याहृतः नै अस्ति। नाम मैत्रः न गच्छति, चैत्रः गच्छति, न मैत्रः इत्यनेन मैत्रभिन्नः इत्यर्थः न, अपि तु मैत्रः न गच्छति इत्यर्थः तत्र विवक्ष्यते। तथा सति तस्य क्रियासङ्गतत्वात् नयः, क्रिया काचन अपेक्षते इति कृत्वा गच्छति पदस्य अनुषङ्गः तत्र अवश्यं वक्तव्यः एव। तदेव अत्र उक्तं। तत्र गच्छति पद अनुषङ्गेण यथा भिन्नवाक्यत्वम् आपद्यते, इष्यते, भिन्नवाक्यत्वं स्वीक्रियते, स्वीकर्तव्यम् आपन्नं, तद्वत् अत्रापि चैत्रः एव पचति इत्यस्मिन्नपि स्थले मुख्यविशेष्यभेदेन तत्र भिन्नवाक्यत्वमेव स्यात्, वाक्यभेदः स्यात्। यतोहि चैत्रोऽपि मुख्यविशेष्यः, चैत्रान्योऽपि मुख्यविशेष्यः। यथा अत्र चैत्रः गच्छति, न मैत्रः, चैत्रभिन्नः, चैत्रभिन्नः इति सामान्यतः उच्यते। यः मैत्रः वस्तुतन्त्रे चैत्रापेक्षभिन्नः मैत्रः, सः गमनानुकूलकृत्यभाववान्। चैत्रः गमनानुकूलकृतिमान्, मैत्रः गमनानुकूलकृत्यभाववान्। एतदेव कृतिमान्, अन्यः कृत्यभाववान्। तद्वदेव अत्राप्यस्ति। अत्र भिन्नवाक्यत्वमस्ति इति कृत्वा चैत्रः एव पचति इत्यस्मिन्नपि स्थले तुल्यः शाब्दबोधः जायते इति कृत्वा भिन्नवाक्यत्वं स्यात्। भवता कथं तत्र एतत् क्रियते? भवन्मते अयं दोषो नास्ति वा इति चेत् नास्ति। अस्मन्मते तु चैत्रवृत्तिः चैत्रान्य अवृत्तिश्च एककर्तृका भावना इति बोधः। चैत्रः एव पचति इत्यस्ति। चैत्रः वृत्तित्वसम्बन्धेन भावनायामन्वयति, चैत्रवृत्तिर्भावना इत्येवम्। एवकारवशात् चैत्रान्य अवृत्तिः, अन्ययोगव्यावृत्तिः वक्तव्या, तस्मात् चैत्रान्य अन्य इति लब्धम्, अवृत्तिः व्यावृत्तिः क्रियते इति। चैत्रान्य अवृत्तिश्च एककर्तृका भावना, आख्यातेन संख्या बुध्यते, कर्ता च लक्ष्यते, तस्मादेककर्तृका भावना इत्येवं तत्र शाब्दबोधः। भवतापि इदानीं चैत्रस्य एवं तत्र स्वीकृतम्। अन्ये अन्यस् नाम अन्ये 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 अन्यस्मिन्, अन्ये इति न भवति, अन्यस्मिन् तत्र एवकारार्थभूतः यः भेदः, तादृशभेदे चैत्रस्य अन्वयः भवतापि तत्र स्वीकृतः। चैत्रान्य अवृत्तिः इत्यस्मिन् स्थले इति चेत् तत्र उच्यते भेदे च चैत्रप्रतियोगिकत्वं पार्ष्ठिकम्। चैत्रवृत्तिः अन्य अवृत्तिश्च एककर्तृकभावना इत्येव आदौ भवति। तत्र अन्य घटकीभूतभेदे चैत्रस्य प्रतियोगिकत्वसम्बन्धेन भानम् अग्रे गम्यते, अग्रे अवगम्यते, मानसबोधे अवगम्यते। तदेव पार्ष्ठिकमित्येवम् उक्तम्। एवं यद्युच्यते तर्हि प्राथमिकबोधवेलायां चैत्रवृत्तिः अन्य अवृत्तिः, अन्यो नाम कः इति स्पष्टतया यदि निरूपणं न क्रियते तर्हि तत्र चैत्र अन्यशब्देन चैत्रेऽपि अन्यत्वमस्ति। कथं? चैत्रः घटापेक्षया अन्यः, तर्हि अन्य अवृत्तिः इति बाधितार्थः स्यात्। चैत्रवृत्तिः भावना,
अन्य अवृत्तिश्च इयं भावना चैत्रोऽपि अन्यः भवितुमर्हति घटापेक्षया तर्हि चैत्रवृत्तिः अन्य अवृत्तिः चैत्रोऽप्यन्यः अन्य इति बाधितार्थः स्यात् अतः प्राथमिकबोधवेलायामेव तस्य भानमपेक्षते इति यदि उच्यते तत्र उक्तम् एवकारस्यैव वा तत्र लक्षणा इति न विरोधः एवं वा वदामः पारष्टिकबोधवेलायां चैत्रान्य इति मास्तु प्राथमिकबोधवेलायामेव चैत्रान्यः इति चैत्रान्य अवृत्तिः इति स्पष्टतया भेदे चैत्रः विशेषणमिति प्रतीयते तदर्थञ्च एवकारस्यैव तत्र लक्षणा तत्र लक्षणा नाम चैत्रान्य अवृत्तित्वम् इति लक्ष्यते अन्य अवृत्तिः इति अंशः शक्यार्थः अन्य अभावः इत्यंशः अन्यः अभावः इत्यंशः शक्यार्थः तत्र चैत्रान्यः इत्यंशस्तु लक्ष्यते अतः एवकारस्यैव वा तत्र लक्षणा इति विरोधो नास्ति इत्येवं अस्मन्मते दोषो नास्ति यदि भवता तथा निरूपणं क्रियते लक्षणया उपपादनं क्रियते तर्हि मयापि लक्षणया उपपादनं कर्तुं शक्यते एवकारस्य तत्र धात्वर्थः कृतोऽन्वेति पाकानुकूलकृतिः कृतिः चैत्रेऽन्वेति संख्यापि चैत्रेऽन्वेति पाकानुकूलकृतिमान् एकत्वविशिष्टश्चैत्रः एवकारस्य चैत्रान्ये लक्षण एवकारस्य शक्यार्थद्वयम् अन्यः अभावः तर्हि अन्यः इति शक्यार्थेन चैत्रान्यः लक्ष्यते अनन्तरम् अपरः शक्यार्थः अभावः तादृश अभावः इति शक्यार्थेन पाकानुकूलकृत्यभाववान् लक्ष्यते तयोः परस्परमन्वयः पाकानुकूलकृत्यभाववान् चैत्रान्यः इति परस्परमन्वयः भवतु इत्येवम् तर्हि दोषो नास्ति किल इति यदि सः अपि लक्षणया तत्र प्रतिपादयितुं प्रभवति पाकानुकूलकृतिमान् चैत्रः पचते इत्यस्य एवकारात् एवकारेण अयं विशिष्टः अर्थः लक्ष्यते एवकारस्य शक्यार्थद्वयम् अन्यः इति अन्यः इत्यंशेन चैत्रान्यः इति लक्ष्यते अभावः इत्यंशेन पाकानुकूलकृत्यभाववान् इत्येवं लक्ष्यते अथवा पाकानुकूलकृत्यभावः इति लक्ष्यते तयोश्च परस्परमन्वयः यथा एकपदोपात्तानामपि परस्परमन्वयः अङ्गीकर्तुं शक्यते श्रमः नास्ति तद्वदत्रापि भवतु इति सोऽपि ब्रूयात् तत्र इदानीं श्रमः एव नास्ति किल इदानीं चैत्रस्य मुख्यविशेषत्वं सर्वं सुस्थं भवति इति चेत् वस्तुतस्तु पक्षः आरब्धः वस्तुतस्तु पचति चैत्रे मैत्रे च अपचति नाम चैत्रः पाकं कुर्वन्नस्ति पचति इति शत्रन्तं सप्तमी चैत्रे पचति सति मैत्रे च अपचति सति कीदृशौ चैत्रमैत्रौ इति प्रश्ने चैत्रः एव पचति इत्युत्तरापत्तिः चैत्रमैत्रौ कीदृशौ इत्यस्ति चैत्रः पचति तर्हि मैत्रः न पचति मैत्रे पाकानुकूलकृतिर्नास्ति चैत्रे पाकानुकूलकृतिरस्ति तर्हि कीदृशौ चैत्रमैत्रौ इति प्रश्नः कृतः तत्र चैत्रः एव पचति इत्युत्तरं स्यात् किमर्थम् अस्माद् वाक्यात् कीदृशः बोधो भवति पाकानुकूलकृतिमान् चैत्रः पाकानुकूलकृत्यभाववांश्चैत्रान्यः इति बोधो भवति तस्मात् कीदृशौ चैत्रमैत्रौ इत्यस्य पाकानुकूलकृतिमांश्चैत्रः पाकानुकूलकृत्यभाववांश्चैत्रान्यः इति यथा उत्तरं साधु तद्वत् तादृश उत्तर समान उत्तर विषयक शाब्दबोधजनक चैत्र एव पचति इति वाक्यमपि तत्र प्रामाणिकं स्यात् इत्युत्तरापत्तिः वस्तुतः नेष्यते लिंग आस्कन्दित प्रश्नस्य लिंग अनास्कन्दितम् उत्तरं न भवति अतः वस्तुतः एवं नेष्यते परन्तु आपद्यते किमर्थं शाब्दबोधे तथा चैत्रस्यैव मुख्यविशेषत्वम् अस्ति कीदृशौ चैत्रमैत्रौ इत्यत्र लिंग आस्कन्दित प्रश्नः अनन्तरं तत्र उत्तरेपि मुख्यविशेष्यः उत्तरवाक्यजन्यशाब्दबोधेपि मुख्यविशेष्यश्चैत्रः स च लिंग आस्कन्दितः एव अस्ति इति कृत्वा लिंग आस्कन्दितः तुल्यं भवति इति कृत्वा एवम् उत्तरं तत्र स्यात् भवति अत एव
इत्येवम् उत्तरम्। अत एव कीदृशश्चैत्रः इति प्रश्ने पचतीत्युत्तरापत्तेः न प्रथमान्तमुख्यविशेषकः बोधः इत्युक्तं पूर्वमेव। कीदृशश्चैत्रः इति प्रश्ने कृते लिङ्ग अनास्कन्दितरूपेण प्रश्नः पचति इत्यपि उत्तरं स्यात्। किमर्थं पचति इत्यस्य चैत्रपदमनुषङ्ग पाकानुकूलकृतिमान् चैत्रः इति। अत्रापि मुख्यविशेष्यत्वं चैत्रस्यैव अध्याह्रियते अथवा पूर्वस्मात् अनुषङ्गः वा क्रियते। तथा सति चैत्रस्यैव मुख्यविशेषत्वं नाम्नः नामार्थस्य मुख्यविशेषत्वं स च लिङ्ग आस्कन्दितः एव भवति। लिङ्ग आस्कन्दितमेव उत्तरं लिङ्ग आस्कन्दितः प्रश्नः लिङ्ग आस्कन्दितमेव उत्तरं भवति इत्येवं नाम इदं सर्वम् एतदादाय मुख्यविशेषमादाय इति प्रथमान्तमुख्यविशेषकः बोधः न भवति। एतादृशदोषः अस्ति। वस्तुतः चैत्रः कीदृश इति प्रश्ने पचति इत्युत्तरं न भवति, परन्तु तत् स्यात् भवन्मते। अतः प्रथमान्तमुख्यविशेषकत्वमिति न ग्राह्यम् इति बोध इत्युक्तं। तर्हि कीदृशी कृतिरिति प्रश्नः से इदमुत्तरं भवति वा? यतोहि कृतिः इति अत्र अस्मिन् प्रश्ने कृतिः मुख्यविशेष्य, पचति इति मीमांसकमतानुरोधेन कृतिर्मुख्यविशेष्या भवति। तर्हि इदानीं मुख्यविशेष्यं तुल्यमस्ति इति कृत्वा कीदृशी कृतिरिति प्रश्नस्य इदमुत्तरं तदपि न लिङ्ग अनास्कन्दितत्वादित्यप्युक्तम्। यथा मुख्यविशेष्यः प्रश्नस्थले भवति तद्वदेव मुख्यविशेष्यः उत्तरस्थले अपेक्षते। कीदृशी कृतिरित्यत्र मुख्यविशेष्या कृतिः लिङ्ग आस्कन्दिता अस्ति। पचति इति यदि उत्तरं दीयते, वस्तुतः उत्तरं न भवति, कथं किमर्थं न भवति इति उच्यते। पचति इत्युत्तरं दीयते चेत् आख्यातेन बुद्धा कृतिर्मुख्यविशेष्या भवति, सा च लिङ्ग अनास्कन्दिता अस्ति। प्रश्ने लिङ्ग आस्कन्दितः प्रश्नः लिङ्ग अनास्कन्दितम् उत्तरम् इत्येवं रीत्या चिन्तयामश्चेत् तादृशलिङ्ग अनास्कन्दितत्वात् अतः तत्र भेदः आगतः इति। लिङ्ग आस्कन्दितप्रश्ने लिङ्ग अनास्कन्दितम् उत्तरं न भवति। अतः मया अयं प्रयोगः स्वरसतः वारयितुं शक्यते, भवता वारयितुं न शक्यते। अतः अनुभवसिद्धमेव भावनामुख्यविशेषकत्वम्। अनुभवानुरोधेनैव अस्माभिरुच्यते भावनायाः मुख्यविशेषत्वम्। एतादृशव्यवहारः यः अस्ति कीदृशौ चैत्रमैत्रो इति प्रश्ने चैत्रः एव पचति इति उत्तरं भवताम् आपद्येत, मम तु न भवति। इदमुत्तरम् असमीचीनत्वं मया स्वरसतः प्रतिपादयितुं शक्यते, भवता स्वरसतः प्रतिपादयितुं न शक्यते। तस्मात् अनुभवसिद्धमेव भावनामुख्यविशेषकत्वम् इत्येवं तत्र भावनायाः मुख्यविशेषत्वं व्यवस्थापितमस्ति। अग्रे व्याख्यानं तदग्रिमकक्षायां पश्यामः। नमस्कारः।